प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तं यावन्तो गृह्याः स्मस्तेभ्यः कमकरं पशूनागुं सर्वासि सर्व यजमानस्य सर्व मे यच्छैक एव रुद्रो न द्वितीयायतस्थ आकुस्ते रुद्रपशुस्तञ्जुष स्वैषते रुद्रभाग सहस्वस्राम्बिकया तञ्जुषस्वभेषजं गवेश्वाय पुरुषाय भेषजमधो अस्मभ्यं भेषजगुं सुभेषजं यथा सती सुगं मेषाय मेष्या अवाम्बरुद्रमदिमह्यवदेवं त्रयम्बकम् यथा न श्रेयसः करद्यधानो वस्य स करद्यधानः पशुमतः करद्यधानो व्यवसाययात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मक्षीयमामृतात् एष ते रुद्रभागस्तञ्जुषस्वतेनावसेना परो मूजवतोतीह्यवतत धन्वा पिनाकहस्त कृत्तिवासाः